श्रीगणेशाय नमः श्रीगुरुभ्यो नमः हरि ओम् ॐ अस्य श्रीरुद्रकवचस्तोत्रमहामन्त्रस्य दुर्वासऋषिः अनुष्टुप्छन्दः त्र्यम्बकरुद्रो देवता रां बीजं श्रीं शक्तिः ह्रीं कीलकं मम मनसोऽभीष्टसिद्ध्यर्थे जपे विनियोगः रामित्यादि षडङ्गन्यासः ध्यानम् शान्तं पद्मासनस्तं शशिधरमुकुटं पञ्चवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशुमभयदं दक्षभागे वहन्तं नागं पाशं च घण्टां प्रलयहुतवहं शाङ्कुशं वामभागे नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि दुर्वास उवाच शिरसा देवं स्वयं भुं परमेश्वरम् एकं सर्वगतं देवं सर्वदेवमयं विभुं रुद्रवर्म प्रवक्ष्यामि अङ्गप्राणस्य रक्षये अहोरात्रमयं देवं रक्षार्थं निर्मितं पुरा रुद्रो मे जाग्रतः पातु पातु पार्श्वहरस्तता शिरो मे ईश्वरः पातु ललाटं नीललोहितः नेत्रयोस्त्र्यम्बकः पातु मुखम् पातु महेश्वरः कर्णयो पातु मे शम्भुः नासिकायां शिवः वागीशः पातु मे जिह्वाम् ओष्टौ पान्त्वम्बिकापतिः श्रीकण्ठः पातु मे ग्रीवाम् बाहुनश्चैव नाकधृत् हृदयं मे महादेव ईश्वरो व्यातस्तनान्तरं नाभिं कटिं च वक्षश्च पातु सर्वं उमापतिः बाहुमध्यान्तरं चैव सूक्ष्मरूपसदाशिवः स्वरं रक्षतु सर्वेषो गात्राणि च यथाक्रमम् वज्रशक्तिधरं चैव पाशाङ्कुशधरम् तथा गंडशूलधरं नित्यं रक्षतु त्रिदशेश्वरः प्रस्थानेषु पदे चैव वृक्षमूलेन दीतटे सन्ध्यायाम् राजभवने वीरुपाक्षस्तु पातु माम् शीतोष्णाधतकालेषु तु हिनद्रुमकण्टके निर्मनुष्ये समे मार्गे पाहि माम् वृषभध्वज इत्ते तद्रुद्रकवचम् पवित्रम् पापनाशनम् महादेव प्रसादेन दुर्वासमुनिकल्पितम् ममाख्यातं समासेन न भयम् तेन विद्यते प्राप्नोति परमारोग्यं पुण्यमायुष्यवर्धनम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं कन्यार्थी लभते कन्यां न भयं विन्दते क्वचित् अपुत्रो लभते पुत्रं मोक्षार्थी मोक्षमाप्नुयात् त्राहि त्राहि महादेव त्राहि त्राहि त्रयीमय त्राहि माम् पार्वतीनाथ त्राहि माम् त्रिपुरन्तक पाशं खड्वाङ्गदिव्यास्त्रम् त्रिशूलम् रुद्रमेव च नमस्करोमि देवेश त्राहि माम् जगदीश्वर शत्रुमध्ये सभामध्ये ग्राममध्ये गृहान्तरे गमनागमने चैव त्राहि माम् भक्तवत्सल त्वं चित्त्वमादितश्चैव त्वम् बुद्धित्वम् परायणम् कर्मणा मनसा चैव त्वम् बुद्धिश्च यथा सदा सर्वज्वरभयं छिन्दी सर्वशत्रुन्निवक्त्या सर्वव्याधिनिवारणम् रुद्रलोकं स गच्छति रुद्रलोकं स गच्छत्योन्नमः इति स्कन्दपुराणे दुर्वासप्रोक्तम् श्रीरुद्रकवचम् सम्पूर्णम्